सुश्रुतसंहिता अथ उत्तरतन्त्रम् प्रथमोऽध्यायः अर्थात् औपद्रविकम् अध्यायं व्याख्यास्यामः। यथोवाच भगवान् धन्वन्तरिः अध्यायानां 120 यदुक्तम् असकृन्मया वक्ष्यामि बहुधा सम्यक् उत्तरेऽर्थान् इमान् इति। इदानीं तत्प्रवक्ष्यामि तन्त्रम् उत्तरमुत्तमम्। निखिलेनोपदिश्यन्ते यत्र रोगाः पृथग्विधाः शालाक्यतन्त्राभिहिता विदेहाधिपकीर्तिताः ये च विस्तरतो दृष्टा कुमाराबाधहेतवः षट्सुकाय चिकित्सासु ये चोक्ताः परमर्षिभिः उपसर्गादयो रोगा ये चाप्यागन्तवस्मृताः त्रिषष्टिरससंसर्गाः स्वस्थवृत्तं तथैव च युक्तार्थायुक्तयश्चैव दोषभेदास्तथैव च यत्रोक्ता विविधा अर्था रोगसाधनहेतवः महतस्तस्य तन्त्रस्य दुर्गाधस्याम्बुधेरिव आदावेवोत्तमाङ्गस्थान् रोगान् अभिदधाम्यहम् आदौ एवोत्तमाङ्गस्थान् रोगान् अभिदधाम्यहम् संख्यया लक्षणैश्चापि साध्यासाध्यक्रमेण च विद्याद्व्यङ्गुलबाहुल्यं स्वाङ्गुष्ठोदरसंमितं व्यङ्गुलं सर्वतः सार्धं विषं नयनबुद्बुदं सुवृत्तङ्गोस्तनाकारं सर्वभूतगुणोद्भवं फलं भूग्नितो रक्तं वातात् कृष्णं सितञ्जलात् आकाशादश्रुमार्गाश्च जायन्ते नेत्रबुद्बुदे दृष्टिं चात्र तथा वक्ष्ये यथा ब्रूयाद्विशारदः नेत्रायामत्रिभागं तु कृष्णमण्डलमुच्यते कृष्णात् सप्तममिच्छन्ति दृष्टिं दृष्टिविशारदाः मण्डलानि च सन्धीश्च पटलानि च लोचने यथाक्रमं विजानीयात् पञ्चषट् षडेव च पक्ष्मवर्त्मश्वेतकृष्णदृष्टीनां मण्डलानि तु अनुपूर्वं ते तु मध्याश्चत्वारोऽन्त्या यथोत्तरम् पक्ष्मवर्त्मगतः सन्धिर्वर्त्मशुक्लगतो परः शुक्लकृष्णगतस्त्वन्यः कृष्णदृष्टिगतो परः ततः कनीनकगतः षष्ठश्चापाङ्गगस्मृतः द्वे वर्त्मपटले विद्याश्चत्वार्यन्यानि चाक्षिणि जायते तिमिरं येषु व्याधिः परमदारुणः तेजोजलाश्रितं बाह्यं तेष्वन्यत्पिशिताश्रितं मेदस्तृतीयं पटलम् आश्रितं त्वस्थि चापरम् पञ्चमांससमं दुष्टेस्तेषां बाहुल्यमीष्यते किराणां कण्डराणां च मेदसत्कालकस्य च गुणः कालात् परश्लेष्मा बन्धनेक्ष्णोस्तिरायुतः स्थिरानुसारधिर्दोषैर्विगुणैरूर्ध्वमागतैः जायन्ते नेत्रभागेषु रोगाः परमदारुणाः तत्राविलंससौरम्भम् अश्रुकण्डूपदेहवत् गुरुशातोदरागाद्यैर्जुष्टं चाव्यक्तलक्षणैः सशूलं वर्त्मकोशेषु शोकपूर्णाभमेव च विहन्यमानं रूपे वा क्रियास्वक्षि यथा पुरा दृष्ट्वैव धीमान् बुध्येत दोषेणाधिष्ठितं तु तत् तत्र सम्भवमासाद्य यथा दोषं विषञ्जितं विदध्यान्नेत्रजा रोगा बलवन्तस्युरन्यथा संक्षेपतक्रियायोगो निदानपरिवर्जनम् वातादीनां प्रतिघातप्रोक्तो विस्तरतः पुनः उष्णाभितप्तस्य जलप्रवेशात् दूरे क्षणात् स्वप्नविपर्ययाच्च प्रसक्तसर्रोदनकोपशोकक्लेशाभिघातात् अतिमैथुनाच्च शुक्तारनालाम्लकुलस्थमाशनिषेवणाद्वेगविनिग्रहाच्च वेदादथो धूमनिषेवणाच्च छर्देर्विघाताद्ममनातियोगात् बाष्पग्रहात् सूक्ष्मनिरीक्षणाच्च नेत्रे विकाराञ्जनयन्ति दोषाः वाताद्दश तथा पित्तात् कफाच्चैव 13 रक्तात् 16 विज्ञेयाः सर्वजापञ्चविंशतिः तथा बाह्यो पुनर्द्वौ च रोगाः 67 स्मृताः हताधिमन्तो निमिषो दृष्टिर्गम्भीरिका च या यच्च वातहतं वर्त्म तेन सिद्ध्यन्ति वातजाः याप्योऽथ तन्मयक्का च साध्यास्युस्तान्यमारुताः शुष्काक्षिपाकाधीमन्थस्यन्यमारुतपर्ययाः असाध्यो ह्रस्वजाड्यो यो जलस्रावश्च पैत्तिकः
परिम्लायी च नीलश्च याप्यक्काचोऽथ तन्मयः अभिष्यन्दोऽधिमन्थोम्लां जिषितं शुक्तिका च या दृष्टिपित्तविदग्धा च धूमदर्शी च सिद्ध्यति असाध्यत्कफजस्रावो याप्यक्काचश्च तन्मयः अभिष्यन्दोऽधिमन्थश्च बलादग्रतिसञ्चयत् दृष्टिश्लेष्मविदग्धा च ओथक्यो लगणश्च यः कृमिग्रन्थिपरिक्लिन्न वर्त्मशुक्लार्मपिष्टकाः श्लेष्मोपनाः साध्यास्तु कथिताश्लेष्मजेषु तु रक्तास्रावो जकाजातं शोणितार्शौ व्रणान्वितं शुक्रं न साध्यं काचश्च याप्यस्तज्जप्रकीर्तितः मन्थस्यन्दौ क्लिष्टवर्त्म हर्षोत्पातौ तथैव च चिराजाताञ्जनाख्या च चिराजालञ्च यत्स्मृतं पर्वण्यथा व्रणं शुक्रं शोणितार्मार्जुनश्च यः एते साध्या विकारेषु रक्तजेषु भवन्ति पूयास्रावो नाकुलान्ध्यम् अक्षिपाकाच्ययोलजि असाध्याः सर्वजा याप्यत्काचकोपश्च पक्ष्मणः वर्त्मावबन्धो यो व्याधिस्थिरासु पिडका च या प्रस्तार्यर्माभिमांसार्म स्नायुवर्मुत्सङ्गिनी च या पूयालसश्चार्बुदैञ्च शावकर्दमवर्त्मनि तथार्षो वर्त्मशुष्कार्शर्करा वर्त्म यच्च वै सशोफश्चाप्यशोफश्च पाको बहलवर्त्म च अक्लिन्नवर्त्मकुम्भीका विसवर्त्म च सिद्ध्यति सनिमित्तो निमित्तश्च द्वौ असाध्यौ तु बाह्यजौ षट्सप्ततिर्विकाराणाम् एषा सङ्ग्रहकीर्तिता नवसन्ध्याश्रयास्तेषु वर्त्मजास्त्वेकविंशतिः शुक्लभागे दशैकश्च चत्वारः कृष्णभागयाः सर्वाश्रयाः सप्तदश दृष्टिजा द्वादशैव तु बाह्यजौ द्वौ समाख्यातौ रोगौ परमदारुणौ भूय एतान् प्रवक्ष्यामि संख्यारूपचिकित्सितैः इति सुश्रुतसंहितायाम् उत्तरतन्त्रान्तर्गते शालाक्यतन्त्रे औपद्रविको नाम प्रथमोऽध्यायः।